हृदयकमलमध्ये राजितं निर्विकल्पम् सदसदखिलभेदातीतमेकस्वरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दमूर्तिम् विमलपरमहंसम् रामकृष्णं भजामः विमलपरमहंसम् रामकृष्णं भजामः श्रीरामकृष्णः मातापितरौ न प्रीयेते चेत् किमपि फलं न यच्छति चैतन्यदेवः

तदा तदा आगत्य भवतीं दृष्ट्वा गच्छामि इति मास्टरं निन्दनदृष्ट्या पुनः त्वाम् एतद्वदामि तव मातापितरौ त्वं वञ्चितवानसि तव मातापितरौ त्वां, माता त्वां, माता त्वां प्रसूय पालयित्वा वर्धितवन्तौ स्तः इदानीं तव एव अपत्यानि जातानि सन्ति तथापि त्वं पत्न्या सह गृहं त्यक्त्वा निर्गतवानसि तथापि भावयसि त्वम् एकः आचारशीलवैष्णवः इति तव पित्रे तव धनस्य आवश्यकता नास्ति अन्यथा धिक् त्वाम् इति अवदिश्यम् प्रकोष्ठस्थाः सर्वे इदानीं मौनेन उपविष्टाः सन्ति मनुष्यस्य ऋणानि श्रीरामकृष्णः मनुष्यस्य अनेकानि ऋणानि भवन्ति तानि देवऋणं ऋषिऋणं मातृऋणं पितृऋणं स्त्रीऋणम् इत्यादीनि मातापित्रोः ऋणं न प्रत्यर्प्यते चेत् किमपि साधयितुं न शक्यते पत्नीऋणम् अपि प्रत्यर्पणीयमेव हरीशः पत्नीं त्यक्त्वा अत्र आगतवान् अस्ति तस्याः आहारवसत्यर्थम् अनुकूलता यदि न अभविष्यत् तर्हि अहं तं त्वं नीचेषु अग्रगण्यः इति अवदिश्यम् ब्रह्मज्ञानलाभानन्तरं स्वपत्नी साक्षात् भगवतीरूपेण दृश्यते ब्रह्मज्ञानप्राप्त्यनन्तरं स्वपत्नी भगवतीत्वेन एव दृश्यते सर्वभूतेषु भगवती मातृरूपेण अस्ति एतत् चण्ड्यामुक्तमस्ति सा एव तव जन्मदात्री माता केषाञ्चन वचनं भिन्नं व्यवहारः भिन्नः मया दृश्यमानाः स्त्रियः सर्वाः भगवती एव अतः एव अहं बृन्दां सेवकीं किञ्चिदपि निन्दितुं न शक्नोमि केचन श्लोकान् जलपानवत् अनायासेन वक्तुं शक्नुवन्ति विषयान् निरर्गलं वक्तुं शक्नुवन्ति किन्तु व्यवहारे तु ते अन्यमनुष्याः रामप्रसन्नः तस्मै हठयोगिने कथं दुग्धं च च कल्पनीये इति चिन्तयन् अटन्नस्ति සාधुසේවා කරනिया ඉති මනුහු උක්තවානස්තිී ඉති සහ වදතිকিු තස්्य वृද්ධමාත්‍රය කාදිතුම් කිමපිනාස්ති සාස්වයම් විපඩිම්ගත්වා ආගक्षති මම කෝපහඒවා ආගक्षති.